उदर्चिषस्ते रङ्गेन्द्रपादावनि बहिर्मणीन् अन्तर्मणिरवं श्रुत्वा मन्ये रोमाञ्चिताकृतीन् विधेहि शौरेर्मणिपादुके त्वं पिपद्यमाने मयि रश्मिजालैः आसीदतामन्तककिङ्कराणां वित्रासनान् वेत्रलता विशेषान् मुकुन्दपादावनिमध्यनाट्या मूर्धन्यया निष्पततो मुमुक्षोः आब्रह्मलोकादवलम्बनार्थं रत्नानि ते रश्मिगणं सृजन्ति आसूर्यवेद्यां रजनीं प्रजानाम् आलोकमात्रेण निवारयन्ति अमोघवृद्धिर्मणिपादरक्षे मुरद्विषो मूर्तिमती दया त्वम् रङ्गेशपादावनितावकानां रत्नोपलानां द्युतयः स्फुरन्ति श्रेयःफलानां श्रुतिवल्लरीणाम् उपघ्नशाखा इव निर्व्यपायाः कस्यापि पुंसः कनकापगायाः पुण्ये शलीलं पुलिनेशयाळोः समीपवृत्तिर्मणिपादुके त्वं संवाहयन्तीव पदं करैः स्वैः दिदृक्षमाणस्य परं निधानं स्नेहान्विते योगदशा विशेषे संवित्प्रदीपं मणिपादरक्षे सन्धुक्षयन्तीव मरीचयस्ते समाधिभाजां तनुते त्वदीया रङ्गेशपादावनिरत्नपङ्क्तिः स्थानं प्रयातुं तमसः परं तत् प्रदीपकृत्यं प्रभया महत्या बध्नासि रङ्गेश्वरपादरक्षे मन्ये यथार्हं मणिरश्मिजालैः सेवानतानां त्रिदशेश्वराणां शेषापटीं शेखरसन्निकृष्टां भजन्ति रङ्गेश्वरपादरक्षे प्रकल्पयन्तो विविधान् पुमर्थान् उदर्चिषश्चिन्तयतां जनानां चिन्तामणित्वं मणयस्त्वदीयाः नाथस्य दत्तेन दराजकन्या पातुं शुभान् पादनखेन्दुरश्मीन् मणिः प्रभाभिः प्रतिपन्नपक्षां लीलाचकोरीमिव पादुके त्वाम् जनस्य रङ्गेश्वरपादुके त्वं जातानुकम्पा जनयस्य यत्नात् आकृष्य दूरान् मणिरश्मिजालैः अनन्यलक्ष्यानि विलोचनानि रङ्गेशपादावनितावकीनैः स्पृष्टाः कदाचिन्मणिरश्मिपाशैः कालस्य घोरं न भजन्ति भूयः कारागृहान्तेषु कशाभिघातम् रत्नानि रङ्गेश्वरपादरक्षे त्वदाश्रितान्यप्रतिघैर्मयूकैः आसेदुषीणां श्रुतिसुन्दरीणां वितन्वते वर्णनिचोळलक्ष्मीम् निद्रारसप्रणयिनो मणिपादरक्षे रङ्गेश्वरस्य सविधं प्रतिपद्यमाना शय्याफनीन्द्रमभितो भवती विधत्ते रत्नांशुभिर्यवनिकामिव दर्शनीयाम् सद्यस्त्वदुग्रहदशानमिताकृतीनां स्रस्तांशुकं निजरुचा मणिपादुके त्वम् पद्मासहाय परिवारविलासिनीनां पट्टांशुकैरिव पयोधरमावृणोषि देवस्य रङ्गवसतेः पुरतः प्रवृत्तैः उद्धूतविश्वतिमिरां मणिरश्मिजालैः मन्ये मदीयहृदयायतनप्रवेश माङ्गल्यदीपकणिकां मणिपादुके त्वाम् आकीर्णरत्ननिकरां मणिपादुके त्वां
रङ्गेश्वरस्य ललितां विपणिं प्रतीमः यत्संश्रयेन भवति स्थिरभक्तिमूल्यम् कैवल्यमत्र जगतां क्रयविक्रयार्हम् व्यङ्क्तुं क्षमं भगवतो जगदीश्वरत्वम् वज्राङ्कुशध्वजसरोरुहचक्रचिह्नम् आश्लिष्य निर्भररुचिं मणिपादुके त्वाम् आसीदनाभरणसुन्दरमङ्घ्रिपद्मम् रत्नप्रभापटलचक्रमनोहरा त्वम् पद्मारुणं पदमिदं त्वयि रङ्गभर्तुः मन्ये तदेतदुभयं मणिपादरक्षे चक्राब्जमण्डलमकिञ्चन रक्षणार्हम् त्रासात् स्वयं प्रणमतां दनुजेश्वराणां सङ्ख्येवलूनशिरसामपि मौलिरत्नैः आयोजयत्यनुकलं मणिपादुके त्वां सैरन्ध्रिकेव मुरवैरिकृपाणधारा आस्कन्दनानि विबुधेन्द्रशिखामणीनां त्वामाश्रितान्यसुरसूदनपादरक्षे रत्नानि ते स्तुतिसुवर्णपरीक्षणार्थे नूनं भजन्ति निकषोपलतां कवीनाम् पादावनिप्रणयिनां प्रतिपादितार्थां क्रीडा सरोजमिव शौरिपदं वहन्तीं प्रत्युक्तरत्ननिकरप्रतिपन्नशोभां पश्यामि रोहणगिरेरधिदेवतां त्वाम् यामेव रत्नकिरणैर्मणिपादरक्षे चूडापदे तनुभृतां भवती विधत्ते शक्रादिदैवतशिखामणिरज्यमानैः तामेव ते प्रकटयन्ति पदैरभिख्याम् रत्नाङ्कुरैरविरला मणिपादरक्षे पाकोन्मुखैः परिगता परुषार्थसस्यैः देवेन रङ्गपतिना जगतां विभूत्यै केदारिकेव कृपया परिकल्पिता त्वम् निर्धूतमोहतिमिरास्तव रत्नदीपैः निर्विश्यमानविभवं नदराजपुत्र्या प्रत्यक्षयन्ति निगमान्तनिगूढमर्थम् पादावनि त्वयि निवेशितभावबन्धाः रत्नोपलप्रकरसम्भव एष दूरात् रङ्गाधिराजचरणावनितावकीनः आर्द्रापराधपरिखिन्नधिजां प्रजानाम् आश्वासनार्थजिवभाति करप्रसारः व्यामुह्यतो विषयिबालमृगान्मदीयान् संसारघर्मजनितासु मरीचिकासु पादावनि प्रगुणरत्नमयूखजालैः आकृष्य विश्रमजकेशवकान्तिसिन्धौ अन्तर्निधाय मुनिभिः परिरक्ष्यमानाम् आत्मीयरश्मिगुणितां मणिपादरक्षे रङ्गेशपादकमलप्रतिपन्नमुद्राम् नीवीमवैमि भवतीं निगमान्तवाचाम् रामस्य रङ्गवसतेश्चरणानुषङ्गात् काष्ठां गतां भुवनपावनतां दधानाम् पादावनि प्रचुररत्नशिलानिबद्धा संसारसन्तरणसेतुरसि प्रजानाम् दिविषं मकुटेषु सञ्चरन्त्याः प्रचुरस्ते मणिपादुके प्रकाशः दिविरङ्गपतेर्महोत्सवार्थं वितता वन्दनमालिकेव भाति प्रभवन्ति दवीयसां स्वभावात् तव रत्नानि मुकुन्दपादरक्षे अयसामिव हन्तलोककान्ताः कठिनानां मनसां विकर्षणाय परिपश्यति देवि रङ्गनाथे रहसि त्वं सविधे निविश्य लक्ष्म्याः परिपुष्यसि रत्नधामभिस्वैः अनसूयेव मनोज्ञमङ्गरागम्
तव रत्नकरार्पितं नवीनं परिगृह्य स्थिरमंशुकं मनोज्ञं जरदं शुकवत्सुखेन देहं कृतिनः केशवपादुके त्यजन्ति अभितो मणिपादुके निबद्धैः कृतसंस्कारविशेषमात्मरत्नैः कुरुते भवते पदं मुरारेः कठिनेऽस्मिन् हृदि मे निवेशयोग्यम् निजरत्नकराञ्जलैर्मदीयान् अपराधानवधूय दत्तसाम्या रमया सहितस्य रङ्गभर्तुः पदयोरर्पय पादुके स्वयं माम् रश्मिजालपरिवेशबन्धुरा रङ्गभूमिपतिरत्नपादुके विश्वलोचनविहङ्गहारिणी वागुरेव विदता विराजसे मानसाम्बुजविकासहेतुभिः सेविता मणिगणैः प्रभाकरैः पादुके वकसि सद्भिराश्रिता देवि विष्णुपदसम्पदं नवाम् अधिशयितपणीश्वरस्य शौरेः स्वयमधिरूढपदोपधानपार्श्व मणिवलयजुषाकरेण मन्दं स्पृशसि पदावनिपादयोर्युगं तत् भवत्यन्ते त्वां प्रणतस्य जन्तोः तदोकोग्रज्वलनं त्वत्प्रकाशैः यतो नाड्या मध्यमया विनिर्यन् गतिं विन्देत् केशवपादरक्षे अशिथिलपरिणद्धा रश्मिजालैर्मणीनां दुरधिकमतमं नः पारमारोपयन्ती कमलनयनमाद्यं कर्णधारं दधाना भवसि भवपयोधेः पादुके पोतपात्री मणिगणकिरणैस्ते कल्पिते गुल्मभेदे मृगयुरिव कुरङ्गीं त्वां पुरस्कृत्य भव्याम् हरति चरणरक्षे भक्तिपाशावरुद्धं हृदयहरिणयूथं प्राणिनां रङ्गनाथः परिचितपदमूला पादुके रङ्गिणस्त्वं प्रभवति भुजमध्ये कौस्तुभोऽयं तथापि भवति वृषमधस्तात्तेजसा भव्यभूम्ना शलभितदुरितानां तावकानां मणीनां कल्पश्रेणी दिनपरिणतौ जन्तुजाले प्रसुप्ते विश्वव्याप्ते जगति तमसा पादुके तादृशेन स्त्यानालोकैस्तव मणिगणैः वासगेहप्रदीपाः सम्पद्यन्ते सह कमलया जागरूकस्य यूनः श्रीरङ्गेन्दोश्चरणकमलद्वन्द्वसेवावलेपात् आरूढायां त्वयि मखभुजामानतान्मौलिभागान् तेषां चूडामणिभिरणगैस्तावकानां मणीनां केशाकेशि प्रभवति मितस्त्रासलेशोज्झितानाम् त्वद्रत्नोपलरश्मिपञ्चरतनुत्राणं स्थिरं बिभ्रतः मातर्माधवपादुकेन तु पुनर्हस्तैः स्पृशन्त्याकुलैः दूरोत्सिक्तदुराड्यजिह्वलबिलद्वापालगोपानल ज्वालामित्रकठोरवेत्रलतिका दत्तार्धचन्द्रं वपुः संवर्तोदितसूर्यकोटिसदृशीं रङ्गेशपादावनी प्रस्तौषि प्रतियत्नरत्ननिकरज्योतिश्छटामुद्भटां तन्मन्ये तदनन्यसूरिपरिषन्मध्ये निवेशायनः तादृग्वासरसे पिबेत्तुमचिरादस्माकमन्धं तमः सलीलं विन्यस्य त्वयि चरणरक्षे निजपदं यदृच्छा निष्क्रान्ते विहरति हरौ रङ्गरसिके दिशासौधानष्टौ जनयसि तदा निर्भरमिलन् मणिच्छाया माया घनघटितकेतुः व्यतिकरान्
महार्घैराश्लिष्टम् मणिभिरवधूतद्युमनिभिः कथञ्चित् क्षेत्रज्ञैरधिगतपदामम्ब भवति मुकुन्देन त्रातुम् पदकमलमूले विनिहितम् निराबाधाम् मन्ये निधिमनघवाचाम् निरवधिम् तापत्रयम् निरुन्धे पचति कषायान् विशोषयति पङ्कम् तेजस्त्रिजयमिदम् ते शङ्के रङ्गेन्द्रपादुके तेजः इति श्रीपादुकासहस्रे रत्नसामान्यपद्धतिः पञ्चदशी।